कान्तः कामः कामप्रदप्रभुः। युगादिवद्युगावर्तो नैकमायो महाशनः। अदृश्यो व्यक्तरूपश्च सहस्रयुगन्तयुत। इष्टो विशिष्टशिष्टेष्टः शिखण्डी नदिदेव पुरन्दरः। अशोकस्तारणस्तारः शूरशौरिर्गणेश्वरः। अनुकूलशतावर्तः पद्मी पद्मनिवेक्षणः। पद्मनाभोरविन्दाक्षः पद्मगर्भशरीरवृत। महर्धिरुद्धो वृद्धात्मा महाक्षो गरुडध्वजः। अतुलशरभो भीमः समयज्ञो हविर्हरिः। सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः। निक्षरो रोहितो मार्गो हेतुर्दामोदरः सः। महीधरो महाभागो विधिर्गणेश्वरः। विजितात्मा विधेयात्मा सत्त्व।